आज जो प्रतियोगिता यहाँ होनी है, दो प्रतियोगिताएं होनी है यहाँ पे। भाषण प्रतियोगिता शिक्षकों के लिए और बच्चों के लिए है, छात्र वर्ग के लिए जो है डिबेट यानी वाद विवाद प्रतियोगिता। पहले हम लोगों ने भाषण प्रतियोगिता रखी है। तो भाषण प्रतियोगिता के कुछ नियम हमारे जो निर्णायक मंडल है उन्होंने निर्धारित किए हैं। वे नियम मैं आपको पढ़ के सुना देता हूँ, आप ध्यानपूर्वक सुने, क्योंकि उन्हीं नियमों के आधार पर आपको अंक मिलेंगे और उसी से आपकी जो विजेता का निर्धारण होगा। अतः ध्यान से सुने इनको। शिक्षकों और शिक्षिकाओं का भाषणार्थ विषय नैतिकता आंदोलन आज की आवश्यकता एवं शिक्षक की भूमिका रहेगा। ये आप सभी को क्लियर है। छात्र छात्राओं हेतु वाद विवाद प्रतिस्पर्धा का विषय युवाओं में राष्ट्रबोध आजादी से पूर्व एवं पश्चात रहेगा। प्रतियोगिता में कुल अंक 300 निर्धारित रहेंगे, जिनमें निर्णायक मंडल के अध्यक्ष जो है हमारे उनके 100 अंक हैं, जिनमें से और बाकी जो 4 सदस्य हैं उनके 50 अंक के हिसाब से 200 अंक रहेंगे, यानी कुल 300 अंक हो गए। 100 तो निर्णायक मंडल अध्यक्ष के हैं और 50-50 अंक जो बाकी 4 सदस्य हैं उनके होंगे। अंक निर्धारण में विषय वस्तु जो मुख्य निर्णायक हैं उनके जो अंक इस प्रकार से होंगे कि 20 अंक तो जो उनके विषय वस्तु के होंगे, भाषा के 40 अंक, अभिव्यक्ति के 20 अंक और समग्र प्रभाव के 20 अंक रहेंगे। और बाकी जो सदस्य हैं अपने निर्णायक मंडल के उन सभी के विषय वस्तु के 10 अंक रहेंगे, भाषा के 20 अंक रहेंगे, अभिव्यक्ति के 10 अंक रहेंगे और समग्र प्रभाव के 10 अंक रहेंगे। भाषण एवं वाद विवाद प्रतियोगिता का समय 5 मिनट रहेगा। विशेष रूप से ध्यान देने की बात है ये कि समय हमने निर्धारित किया है 5 मिनट का। 5 मिनट के बाद में चेतावनी स्वरूप घंटी बजेगी, ये बैल यहाँ से बजेगी। इसका मतलब ये है कि आपको 1 मिनट और मिलेगा उपसंहार के लिए, यानी 5 मिनट के बाद में 1 मिनट आप उपसंहार कर सकते हैं। और जैसे ही 6 मिनट हो जाएंगे बैल बजेगी। बार-बार बैल बज जाती है, यानी बैल एक बार बजेगी, आपको फिनिश करना है उसमें। यदि बार-बार बैल बजती है तो आपका भाषण जो है प्रतियोगिता से बाहर कर दिया जाएगा। विशेष बात है 6 मिनट के बाद में अगर बार-बार आप लगातार जारी रखते हैं, बैल बजती रहती है, तो आपका भाषण निरस्त कर दिया जाएगा। प्रथम पुरस्कार की पात्रता शिक्षकों हेतु कुल अंकों में से 90% अंक यानी 270 अंक न्यूनतम रखे गए हैं। मेरे जो सारे निर्णायक हैं उनका जो एवरेज मार्क्स है वो 90% होंगे, तभी आप मुख्य जो प्रथम पुरस्कार के भागीदार होंगे। द्वितीय पुरस्कार की पात्रता शिक्षकों हेतु कुल अंकों के 80% यानी 240 अंक कुल जो न्यूनतम होंगे, तभी आपको द्वितीय पुरस्कार मिलेगा। तृतीय पुरस्कार की पात्रता शिक्षकों हेतु कुल अंकों के 70% यानी 210 अंक न्यूनतम होंगे, यानी कुल 70% मार्क्स यदि आपके आते हैं तभी आप तृतीय पुरस्कार के भागीदार होंगे। उक्तानुसार अंक प्राप्त नहीं होने पर पुरस्कार चयनार्थ अंतिम निर्णय निर्णायक मंडल का होगा। वो सर्वाधिकार सुरक्षित कमेटी है, वो अपने हिसाब से आपको मार्क्स देगी। छात्र नहीं है तो दोबारा पढ़ा। तो इसलिए शिक्षकों का ये है इस प्रकार से। हाँ, विशेष जो बात आपको ध्यान रखनी भाषण में अपने में, भाषण या वाद विवाद में विषय वस्तु स्तरीय प्रमाणित होनी चाहिए। और एक विशेष बात और है, विषय वस्तु राष्ट्र विरोधी, सरकार विरोधी एवं सामाजिक समरसता को भंग करने वाली नहीं होनी चाहिए। अगर होती है तो भी आपका भाषण नहीं माना जाएगा। धन्यवाद। अब प्रतियोगिता हम शुरू करने जा रहे हैं। प्रतियोगिता का शुरू करते हैं। सर्वप्रथम अजमेर संभाग से नरेंद्र मेहर जी। ओम श्री गुरुभ्यो नमः। नमांसि निर्णायकेभ्यः। अजयमेरु संभागस्य भीलवाड़ा जनपदस्य हमीरगढ़स्थे राजकीय वरिष्ठोपाध्याय संस्कृत विद्यालये कार्यरतोऽहं नरेंद्र महर्षिः अद्य तनीयायाम् अस्याम् आयोजितायां प्रतियोगितायां माघमहोत्सवम् अभिलक्ष्य एषा या आयोजिता अस्ति। अस्मिन् नैतिकता आन्दोलनम् अद्यतनीया आवश्यकता तत्रापि च शिक्षकाणां भूमिका इति विषयम् आलक्ष्य किञ्चित् विवक्षे। मान्याः, सर्वत्र प्रसिद्धेयमुक्ति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। तदा एतयोः द्वयोरपि प्रतिष्ठयोः संस्कृत्योः मूले किमस्ति इति ज्ञातुम् इच्छामः। तदा सास्ति शुभा शुभावबोधिनी, पुण्या पुण्यविवेचिनी, सत्कर्म प्रेरयित्री तथा च सर्वदा भाषाणां या मूलस्रोतरूपेण अस्ति। तदा मान्याः सास्ति अस्माकं शुभाशुभावबोधिनी तथा च सत्कर्म निवेदिनी, दुष्कर्म तिरोधात्री एषा नैतिकता।
तदा नैतिकता इति शब्दं स्वीकृत्य किञ्चित् वदामश्चेत् नीयते अनया इति नीतिः, नीतेः इदम् इति नैतिकं, नैतिकस्य भावः नैतिकता। तदा नैतिकता अस्माकं जीवने इति चिन्तयामः तदा एवं ज्ञायते अस्मासु आवशिष्टोत्पत्तिकालाद् एव अस्ति। तदा वेदोपनिषत्पुराणानि वदन्ति तदा आत्मनः प्रतिकूलानि परेषां न समाचरेत्, मातृदेवो भव पितृदेवो भव। तदा अन्यानि अपि बहूनि तादृशानि उदाहरणानि सन्ति, तानि सर्वाणि उदाहरणानि विज्ञाय एवं ज्ञायते मान्याः यत् अस्मासु एतद् नैतिकता तु धरोहररूपेण अस्मासु अस्ति। तामेव नैतिकताम् समाश्रित्य सुधियः विश्वहितं, राष्ट्रहितं, देशहितं, जातिहितं च चिकीर्षन्ति, दीनान् चिकीर्षन्ति। तथा च सर्वत्र एषा सत्कर्म विधित्सन्ति, तथा दुष्कर्म जिहीर्षन्ति, एषा नैतिकता। तदा मान्याः किम् अस्ति, परञ्च एषा धरोहररूपेण अस्माकं पार्श्वे अस्ति। तथापि वयं अत्र वक्तुम् इच्छामि, महते दुःखाय इदं यत् अस्माकं या युवा सन्ततिः अस्ति, नव आधुनिकसन्ततिः भारतीया अस्ति, सा एतां नैतिकतां प्रति विमुखा अस्ति। तदा मान्याः कारणं किमत्र, यदा एषा अस्माकं समाजः नैतिकतां प्रति विमुखः, यदा अधःपतनं प्रति गच्छति, भ्रष्टाचार चोरकर्म इत्यादिषु रतः भवति, तदा आवश्यकता भवति अस्य नैतिकता आन्दोलनस्य। आन्दोलनम् इत्युक्ते किं, प्रचलितायाः अशिष्टव्यवस्थायाः आमूलपरिवर्तनं। तदा मान्याः नैतिकता आन्दोलनस्य आवश्यकता भवति। तदा अग्रे यदा वदामः अस्मिन् आन्दोलने शिक्षकाणां भूमिका का परिवर्ति, तदा वदामि मान्याः, पूर्वं किम् आसीत्, पुरा वयं अस्मासु को न स्मरति, अस्माकं पितामहेन पितामह्या, मातामहेन मातामह्या वा श्राविताः कथा वयं सर्वेपि स्मरामः। कारणं किमत्र, तत्र वयं सर्वेपि तेषां पार्श्वे उपविश्य कथाः श्रुताः, तान् सेवितवन्तः च। तदा ते अस्मान् स्वज्ञानाधारित अनुभव आधारित कथाः याः सन्ति तेषां पार्श्वे आसन्, ताः अस्मान् श्रावितवन्तः ते। तदा मान्याः तासु कथासु बहु किमपि नैतिकपाठाः तत्र आसन्। तदा नैतिकतायाः ज्ञानं तु अस्माकं तत्र बाल्ये एव भवति स्म। परञ्च मान्याः आधुनिक एषः समाजः, आधुनिकाः एते बालकाः तेषां पार्श्वे न उपविशन्ति, तेषां कथाः न शृण्वन्ति, तथा च न च तान् सेवते एषा सन्तति। मान्याः तदा एतद् दायित्वं यतो हि बालकस्य प्रथमा पाठशाला परिवारः भवति, परञ्च यदा गृहस्थाः परिवारजनाः पराभवं यान्ति तान् नैतिकशिक्षण शिक्षयितुं, तदा एतद् दायित्वं शिक्षकाणाम् उपरि आगच्छति। तदा एव तैत्तिरीयोपनिषदि आह अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्ते वास्युत्तररूपं विद्यासन्धिः प्रवचनं संधानम् इत्यादि विद्यम्। मान्याः यदा शिक्षकः किमपि निश्चयं करोति, तदा तादृशः शङ्कराचार्यः, यः युवावस्थायाम् एव भारतं सम्पूर्णं एकीकर्तुं निर्गतः, तदा तादृशः शिक्षकः यदा किमपि निश्चयं करोति, तदा सम्पूर्णं भारतं वेदान्तादिदर्शनं शिक्षयितुं शक्नोति। यदा कश्चन शिक्षकः चाणक्यः भवति, तदा सम्पूर्णं राष्ट्रम् एकीकृत्य चन्द्रगुप्तसदृशं चक्रवर्तिनं निर्माति। यदा कश्चन शिक्षकः रामकृष्णपरमहंससदृशः भवति, तदा सः तं कमपि बालकं नरेन्द्रं स्वामिनं विवेकानन्दं कर्तुं शक्नोति। अन्ते मान्याः स्वरचितेन एकेन पद्येन अत्र उपसंह्रियते मया, नैतिकता युतो न यो पुरुषो साम्प्रतं युगे, सः नैतिकता युतो न यो पुरुषः साम्प्रतं युगे निन्द्यः स नेत्रहीनस्य भवति दर्पणं यथा। मान्याः तदा नैतिकता आन्दोलनस्य आवश्यकता भवति। अन्ते यदा चाणक्यः वदति, मान्याः शिक्षकः शिक्षकस्य क्रोडे राष्ट्रस्य निर्माणं प्रलयम् उभयं चापि तस्य क्रोडे क्रीडति, तदा मान्याः एवं एतदपि ज्ञातुं वक्तुं शक्नुमः, शिक्षकस्य एतस्मिन् आन्दोलने भूमिका अपि अत्यावश्यकी। धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। गोविंद कुमार शर्मा जी को, जो अजमेर संभाग से हैं, राजकीय प्रवेशिका संस्कृत विद्यालय जहाजपुर। नीलाम्बुज श्यामल कोमलांगम सीता समारोपित वाम भागम
पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। सर्वेभ्यो नमो नमः। मान्याः भवन्तः सर्वे जानन्ति एव यत् वर्तमानयुगं विज्ञानयुगं विज्ञानस्य आधुनिकप्रौद्योगिक्याश्च माध्यमेन मनुष्यः प्रत्यहं भौतिकविकासाय प्रयतते। एतदर्थं तेन अविरततया नूतनानि यन्त्राणि, नूतनानि उपकरणानि, नूतनाः सुविधाश्च आविष्क्रियन्ते, उपभुज्यन्ते च। किन्तु भौतिकविकासस्य चाकचिक्यजालेऽस्मिन् निमग्नेन तेन नैतिकता विस्मर्यमाणा वर्तते। विकासः तु जायते, किन्तु अस्मै विकासाय आश्रितः मार्गः नीतिसम्मतः अस्ति उत न इति लेशमात्रमपि न चिन्त्यते। वर्तमानयुगस्य इमामेव दुर्दशाम् अवलोक्य प्रोफेसर श्रीनिवासरतः स्वीयायां विज्ञाननौका इत्याख्ये कवितायां लिखति, विश्वबन्धुत्व दीक्षा गुरुणामृतं धर्म संस्कार तत्वं बतास्तं गतं लोक कल्याण शिक्षा समाराधनं हंत विक्रियते काव्य संकीर्तनं हंत विक्रियते काव्य संकीर्तनं यंत्र मुग्धांधता अहर्निशं सेव्यते यंत्र मुग्धांधता अहर्निशं सेव्यते संस्कृति ज्ञान रक्षा न संचिन्त्यते संस्कृति ज्ञान रक्षा न संचिन्त्यते विज्ञान नौका समानीयते ज्ञान गंगा विलुप्तेति न लोक्यते ज्ञान गंगा विलुप्तेति न लोक्यते। ईदृशी एव दुःस्थितिः साम्प्रतं दृष्टिपदम् आयाति। अनया विज्ञान नौकया विकासः जायमानः तु अस्ति, किन्तु नैतिकताया अभावे अयं विकासः विनाशं प्रति एव नेष्यति। वयम् इतिहासं पश्यामश्चेत् जानीमः यत् नैतिकतां विना बहुविध विकास संपन्नोऽपि रावणः विनाशं प्राप्नोत्, किन्तु नैतिकताम् आश्रित्य स्वल्प साधनयुतोऽपि श्रीरामः विजयं प्राप्नोत्। नैतिकताया ईदृशमहिम्नः कारणात् एव संस्कृत साहित्यः चाणक्यनीति, विदुरनीति, नीतिशतकं चेत्यादयः नीतिग्रन्थाः विरचिताः सन्ति। वस्तुतः वास्तविकी प्रगतिः नीतिसहिता एव भवति। अतः समाजे नैतिकताया परमा आवश्यकता भवति। एतादृश महत्वसम्पन्नाया नैतिकताया संस्थापने शिक्षकस्य भूमिका महत्वपूर्णा भवति एव। नैतिकतायाः आदानस्य प्रमुखः कालः भवति विद्याध्ययनकालः। काले तस्मिन् विद्यार्थिनाम् उपरि सर्वाधिकः प्रभावः शिक्षकस्य एव भवति। विद्यारम्भकालात् आरभ्य दीक्षान्तं यावत् विद्यार्थिनः स्वीयं महान्तं कालं शिक्षकाणां सान्निध्ये एव यापयन्ति। तदारभ्य यदि शिक्षकै छात्रेषु नैतिकताया विकासार्थं यत्नः क्रियेत् तर्हि निश्चयेन ते नैतिकताम् आत्मसात् कुर्वन्ति। अतः एव अस्मदीये संस्कृतवाङ्मये शिक्षकस्य कृते एकः अपरः शब्दः प्रयुज्यते, आचार्य इति। यः आचारं ग्राह्यति सः आचार्य। आचार्य एव छात्रान् नीतिपरकं सदाचारं शिक्षयति, ग्राह्यति च। न केवलं विद्यार्थीषु अपि तु सामाजिकेषु अपि शिक्षकस्य महान् प्रभावः भवति। किं कर्तव्यं किम् अकर्तव्यम् इत्येतस्य निर्णयप्रसङ्गे समाजः शिक्षकं प्रति आशाभावेन पश्यति। समाजे जागरणस्य आन्दोलनस्य च प्रमुखः सूत्रधारः भवति शिक्षकः। अतः समाजे अपि नैतिकतायाः विकासार्थं शिक्षकः महत्वपूर्णभूमिकां वोढुं शक्नोति। अतः आहत्य समाजे नैतिकमूल्यानां प्रधान प्रतिष्ठापकः भवति शिक्षकः। अतः आगच्छन्तु वयं सर्वे शिक्षकाः मिलित्वा सर्वत्र नैतिकतां सञ्चारयेम, विकासयेम, संस्थापयेम च। आगच्छन्तु आगच्छन्तु। जयतु संस्कृतं, जयतु भारतम्। इसके पश्चात भरतपुर संभाग से श्री ललित किशोर शर्मा, जो कि राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय करौली से आए। नमो नमः। अद्य अस्माकं विषयः अस्ति नैतिकता आन्दोलनम् अद्यतनी आवश्यकता, पुनश्च शिक्षकस्य भूमिका। प्रथमं वयं चिन्तयामः नैतिकता इति शब्दस्य तात्पर्यं किं भवति। तर्हि आचरणस्य अथवा व्यवहारस्य यः शाखा भवति सा नैतिकता भवति। समाजस्य अन्तः उचितस्य अनुचितस्य च अवधारणां या परिभाषयति सा नैतिकता भवति। पुनश्च ग्रीक भाषायाः एकः शब्दः अस्ति एथोस्।
तेन शब्देन निर्गतो अस्ति अयं शब्दः अस्य तात्पर्यं भवति स्वभावः चरित्रं वा। श्रीमन्तः अस्माकं समाजेन केचन मानदण्डाः सन्ति, वयं तेषाम् अनुसारेण एव अस्माकं कार्यं सम्पादयामः इति तु अस्ति नैतिकता शब्दस्य तात्पर्यम्। इदानीं चिन्तयामः नैतिकतायाः अद्य आवश्यकता का, किमर्थं नैतिकता? तर्हि सर्वत्र शान्तिः स्यात्, सद्भावनाया स्थापना भवेत्। वयम् इदानीं पश्यन्तः स्मः कर्णाटकप्रदेशे कीदृशी स्थितिः जायमाना अस्ति। तत्र वस्त्रविशेषः आवश्यकः अस्ति, शिक्षा अति आवश्यकी नास्ति। तत्र कारणं किं? नैतिकताया ह्रासः अस्ति। पुनश्च वयं पश्यामः कार्यस्थले अपि नैतिकता अति आवश्यकी। इदानीं भवन्तः प्रतिदिनं शृण्वन्ति पठन्ति, इदानीं विधानसभा सत्रमपि प्रचलति, प्रतिदिनं श्रूयते रीट् पेपर् लीक् अभवत्, पेपर् लीक् अभवत्। तत्र कारणं किं? येषां नियुक्तिः तत्र सञ्जाता ते किं कृतवन्तः? ते चिटिङ्ग् कृतवन्तः। अतः कार्यस्थले अपि नैतिकता अति आवश्यकी अस्ति। व्यक्तिगत जीवने व्यावसायिक जीवने च नैतिकता अति आवश्यकी अस्ति। व्यक्तिगत जीवने भवन्तः पश्यन्तु, वयं प्रतिदिनं शृणुमः प्रदेशे देशे विदेशे सर्वत्र स्थाने स्थाने पदे पदे अद्य अत्र दुष्कर्म संजातम्, अद्य अत्र दुष्कर्म संजातम्। तस्य कारणं किमस्ति? नैतिकताया अभावः अस्ति व्यक्तिगत जीवने। अतः तत्रापि नैतिकता अति आवश्यकी अस्ति। पुनः चिन्तयामः व्यावसायिक जीवने भवन्तः पश्यन्तु, भवन्तः शृण्वन्तः कदाचित् विजय माल्या, नीरव मोदी इत्यादीनि नामानि ते किं कृतवन्तः? अत्रत्य धनं स्वीकृत्य पलायितवन्तः। तत्र व्यावसायिके जीवने नैतिकतायाः ह्रासः आसीत्, तदैव तु एवं ते कृतवन्तः। पुनश्च राष्ट्रस्य अखण्डतायाः एकतायाः कृते च नैतिकता अति आवश्यकी अस्ति। कथं? केचन एवं वदन्ति, वयं शृण्वन्तः, अस्माभिः श्रुतं वाट्सएप मध्ये फेसबुक मध्ये, भारत तेरे टुकड़े होंगे हजार। एतत् किमर्थं? नैतिकताया अभावः अस्ति, तदैव तु एवं वदन्ति। अस्माकं परिवारः सुदृढः स्युः, प्रतिदिनम् अस्माकं परिवारेषु विखण्डता जायते, अतः तत्रापि नैतिकता अति आवश्यकी अस्ति। पुनश्च अस्माकं प्रधानमन्त्रीवर्यः पूर्व श्री अटल बिहारी वाजपेयी महोदयः उक्तवन्तः कुत्रचित् किं? कि वयं चन्द्रमसं तु प्राप्तवन्तः, परन्तु अस्यां धरायां कथं जीवामः इति अद्यावधि अपि वयं न चिंतितवन्तः। हम चंद्रमा पर पहुंच गए, लेकिन इस धरा पर कैसे जिया जाए अभी तक हम नहीं सीख पाए। तो इति एतत्तु आसीत् नैतिकता आंदोलनस्य आवश्यकता। इदानीं चिन्तयामः शिक्षकस्य का भूमिका तत्र भवितुम् अर्हति चेत्, ज्ञानेन हीनाः पशुभिः समानाः। भवन्तः बहु विविध रूपेण भवन्तः श्रुतवन्तः, मन्ये अहम् एतत् सत्यम् अस्ति। ज्ञानं पूर्ण रूपेण दातुं केवलं शिक्षकाः एव समर्थाः भवन्ति। यतोहि ये बालकाः भवन्ति किल, ते अधिकं समयं विद्यालयेषु यापयन्ति, आचार्यैः सह यापयन्ति, परिवारम् अतिरिच्य। अतः शिक्षकाः पूर्णरूपेण दातुं समर्थाः भवन्ति। शिक्षा कीदृशी भवितव्या? शिक्षा या विद्या सा विमुक्तये ईदृशी भवितव्या। पुनश्च शिक्षकः कीदृशः भवितव्यः? यतोहि ये बालकाः भवन्ति किल, ते तान् अनुसरन्ति। अतः शिक्षकाः आचरणशीलाः स्युः, दृढप्रतिज्ञाः स्युः, आत्मसंयमः स्युः, इन्द्रिय निग्रहः यस्य स्यात् स शिक्षकः एतादृशः शिक्षकः भवितव्यः। यतोहि बालकाः तान् अनुसरन्ति। यद् बीजं भवति किल, तद् बीजमेव वृक्षस्य रूपेण जायते। अतः बाल्यकाले बाल्यावस्थायां बालकेषु यादृक्ज्ञानं प्रदीयते, तादृशाः एव ते भवन्ति। अतः महोदयाः, इदानीं वातावरणं प्रचलति प्रतियोगितायाः। अतः ये बालकाः असफलाः भवन्ति, ते किं कुर्वन्ति? ते स्वकीय देहं त्यजन्ति। अतः तेषां कृते शिक्षा दातव्या। कीदृशी? न निश्चितार्थात् विरमन्ति धीराः। अन्ते एवम् अहं कथयामि कि यत् स्वर्गे लोके कामदुग् भवति इति परिकल्पना तदैव सिद्धः भवति यदा शिक्षकस्य योगदानं भवति। अतः शिक्षकस्य भूमिका अतीव महत्वपूर्ण भूमिका अस्ति इति उक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्।
रेखा जी, जो कि राजकीय वरिष्ठ प्रवेशिका संस्कृत विद्यालय जाटो बस्ती हिंडौन से आई हैं। सर्वेभ्यो नमः नमः। इदं तु सर्वविदितम् अस्ति यत् इतिहासे अनेकानि आन्दोलनानि भवन्ति। सामाजिक आन्दोलनः, धार्मिक आन्दोलनः, राजनैतिक आन्दोलनश्च आदयः। एते सामाजिकः, धार्मिकः, राजनैतिकः आन्दोलनश्च एते सामाजिक, धार्मिक, राजनैतिक, आर्थिक क्षेत्रेषु परिवर्तनाय समाज देशस्य हिताय एकं प्रभावपूर्णस्य नैतिक आन्दोलनस्य आवश्यकम् अस्ति। परञ्च तदर्थाय नैतिकतायाः ज्ञानम् अत्यावश्यकम् अस्ति। नैतिकतायाः तात्पर्यं ते कार्याणि यः मनुष्य मात्र स्वार्थाय नैव अपितु सर्वहिताय सर्वसमाजाय च करोति। नैतिकता, नैतिक मूल्यानां, नैतिक कर्म, नैतिकता कस्यापि देशस्य, समाजस्य, राष्ट्रस्य च विकासाय महतीं भूमिकां निर्वहन्ति। तद् राष्ट्रम् उत्तरोत्तरं प्रगतिपथे वर्धते एव। नैतिकता आदर्शानां सद्नियमानां प्रणाल्या अस्ति। नैतिकता विश्वासस्य नियमावल्या अस्ति। प्राचीन काले मनुष्य अरण्येषु निवसन् तेष्वेव नैतिकता विद्यमाना अस्ति। प्राचीन कालात् मध्यकाल पर्यन्तं नैतिकता सामाजिक विकासस्य आनुपातिक क्रमे सुव्यवस्थितं। परञ्च अधुना आधुनिक काले यदा मनुष्य प्रवेशं कुर्यात् तदा नैतिकताः पतनं ह्रासं च दृश्यते। वर्तमान काले दिनं दिनं नैतिकताः अवनति ह्रासं च दृश्यते। तेषां मूलं भ्रष्टाचारम् एव अस्ति। नैतिकताः सर्वोच्च स्थानं दत्वा वयं देशस्य प्राचीन परिकल्पना स्वर्णस्य चटकां सार्थकं कर्तुम् एव शक्यते। उत्तम चरित्रस्य निर्माणाय उज्ज्वल भविष्य निर्मातुं सभ्यशिष्ट समाजस्य विकासाय नैतिक आन्दोलनम् आवश्यकम् अस्ति। स्थाने स्थाने श्रूयते दृश्यते च यद् नैतिकता कुत्रापि शेषं नास्ति। अधुना कुप्रवृत्तीनाम् आवृत्तः मनुष्यस्य जीवनं निष्क्रियं शून्यं च सञ्जातम्। अनैतिकता भ्रष्टाचारस्य कारणात् मनुष्यस्य जीवनं पशुवत् नरके एव सञ्जातम्। सभ्यशिष्ट समाजस्य विकासाय धर्मार्थ काम मोक्षाय नैतिक मूल्यानां प्ररोपणाय इदं महत्वपूर्णम् इदम् आन्दोलनम् आवश्यकम् अस्ति। मनुष्यस्य सम्यक् विकासाय विभिन्न ज्ञान तन्तूनां प्रशिक्षितुं रचनात्मक कार्य कर्तुं नैतिकता अति आवश्यकम् अस्ति। वर्तमान समये नैतिकता कुत्रापि न दृश्यते। आदर्श शिक्षकः स्वविवेकेन विचारेण नैतिकताम् आदर्शं प्रस्तुतं करोति। शिक्षकस्य सर्वे गुणाः समन्वय सहृदयता आदयः प्रेरणास्रोतं भवन्ति। छात्राणां चरित्र निर्माणाय उज्ज्वल भविष्य निर्मातुं नैतिक मूल्यानां प्ररोपणाय नैतिकता अति आवश्यकम् अस्ति। परंच नैतिकता कुत्रापि न दृश्यते। शिक्षकः अस्माकं जीवनम् अमृतमयं कृत्वा अमरतत्वं नीयते। सः रीति नीति संस्कृति युक्त शिक्षां दत्त्वा बालकानां प्रशिक्षितुं कृत्वा तान् देश समाज परिवार हितार्थं सुदृढ़ं करोति। अतएव कथ्यते यत् अज्ञानतिमिरान्धानां ज्ञानञ्जनं शलाकया नेत्रमुन्मीलितं येन तस्मै श्री गुरुवे नमः। जयतु संस्कृतं जयतु भारतम्। अब मैं आमंत्रित करता हूँ जयपुर संभाग से डॉक्टर दुर्गा प्रसाद शर्मा जी को। ओम वागर्थायु संप्रक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ अधिमंचम अलंकुर्वाणा पदवाक्य प्रमाणज्ञा निर्णायकाः मम उपमंचम अस्थिता विद्वांसः छात्रा छात्रयश्च। अस्माकम् अद्यतन विषयो अस्ति नैतिकता आंदोलनम्। वर्तमान काले अत्यस्य आवश्यकता शिक्षकाणां भूमिका च। संपूर्ण भारत राष्ट्रस्य वैभवं वयं पश्यामः, वयं जानीमः एव यत् अस्माकं भारतदेशे प्राचीनकाले विश्वगुरु इति सम्मानेन सम्मानितो आसीत्।
अतएव मनुस्मृतौ उक्तम् एतद्देश प्रसूतस्य सकाशादग्र जन्मने स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः पृथिव्यां येऽपि मानवाः निवसन्ति ते भारतीयान् अग्रगण्यान् कृत्वा एव तेषाम् आचरणं कुर्वन्ति स्म। परन्तु अस्माकं भारते वयं पश्यामः यत् छात्राः गुरोराज्ञां न पालयन्ति, शिक्षका कक्षासु गत्वापि न पाठयन्ति, नेतारः स्व उत्कोचं पूरितुं संलग्ना वर्तन्ते। अतः भारत राष्ट्र इदानीं नैतिकतया राशे दरिद्रस्यते। अरे भारत राष्ट्रं वयं पश्यामः चाणक्यं तस्य एतादृशे शिष्य चन्द्रगुप्त आसीत् यत्तेन संपूर्ण भारते न अपितु संपूर्ण विश्वे भारतस्य ध्वजोत्तोलनं कृतं। पश्यामः वयं समर्थगुरु रामदासम् एतेषां शिष्य शिवाजी स्वकीय मराठवाड़ा क्षेत्रे राष्ट्रधर्मस्य प्रचार प्रसारं कृतवान्। परमिदानीं तादृशं महात्म्यं नाश्यति। प्रजा स्व इव तन्त्रयित्वा इति अभिज्ञानशाकुन्तले उक्तमपि वर्तते। तात्कालिका राजानः एतादृशाः आसन्। यदि रात्रोऽपि कश्चित् गच्छति चेत् अविश्रमोऽयं लोकतन्त्राधिकारः इति प्रयोगस्य अस्माभिः अभिज्ञानशाकुन्तले सन्दृश्यते। राजा दुष्यन्तः समर्थ आसीत् चेदपि आश्रम मृगोऽयं न हन्तव्य इति उक्त्वा आश्रम मृगस्य तेन रक्षणं कृतं। पुनः यदा से आमन्त्रितः कश्यपस्य आश्रमे तदा उक्तवान् अहं विनितवेषेण प्रवेष्टव्यानि तपोवनेषु विनितवेषेण प्रवेष्टव्यं। यदा शकुन्तलां प्रति आकृष्टोऽपि स किम् उक्तवान् यत् असंशयं क्षत्र परिग्रह क्षमा यदार्यम् अस्याम् अभिलाषी मे मन शतामि संदेह पदेषु वस्तुषु प्रमाणम् अंतःकरण प्रवर्तय। तादृशाः राजानः आसन्, तादृशी प्रजा आसीत्। इदानीं तादृशा राजा तादृशी प्रजा भवितव्या। तदा एव वयं विश्वगुरुत्वम् अलङ्कर्तुं शक्ष्यामः। एतत् महात्म्यं के अङ्गीकुर्यात्? एतत् कार्यं के कर्तुं शक्नोति? एतत् कार्यम् आचार्य कर्तुं शक्नोति। यतोहि आचार्य इत्यत्र एव आचार्य परमो धर्म इत्यस्य उल्लेखः वर्तते। यः स्वयं आचार्यवान् भवति स एव आचार्य भवति। परं यदि आचार्य स्वयं कक्षासु गत्वा न पाठयन्ति, स्वं दायित्वबोधं न करिष्यन्ति चेत् अस्माकं सन्ततयः, अस्माकं छात्राः, अस्माकं भारत राष्ट्रस्य समग्रे विश्वे नेतृत्वं कथं करिष्यन्ति? अतः सर्वप्रथमम् आचार्याणां कृते उपदेशः भवेत् यत् ते कक्षासु गत्वा बालकान् पाठयेयुः। मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव इति रीत्या प्रतिदिनं कक्षासु पाठः भवेत्। अस्माकं भारतस्य भगवते रामस्य तत्र पाठः स्यात्। रावणः अन्यायी आसीत्, रामः न्यायप्रियः आसीत्, अतः रामः विजितः, सत्यमेव जयते इत्यस्य पाठः भवेत्। भगवान् श्रीकृष्णः शस्त्रं न सञ्चालितवान् परन्तु सत्यस्य पक्षं स्वीकृतवान् इति छात्राः अस्माभिः पाठनीयाः। परम् अस्माभिः इदानीं छात्राणां कृते तादृशी शिक्षा नास्ति। अतः सर्वत्र वेदानां का स्थितिः जाता? वेदान् कोऽपि न पठति। पुराणानि इदानीं पृष्ट्वा पानीयेषु पाच्यन्ते। इदानीं वेदा विदीर्य वितिकासु विदीर्यन्ते। परं तादृशी स्थितिः नास्ति। वयं शास्त्राणाम् अध्ययनं न कुर्मः। भारतदेशे ऋषीणां देशे अत्र तादृशः ऋषयः तादृशः विद्वांसः आसीत् ये सर्वेषां शास्त्राणां रचनां कृतवन्तः। अन्तरिक्षज्ञानं वा भवतु वा शिक्षा वा भवेत्, आध्यात्मिकी चेतना वा भवेत्, मानवस्य यदि संचार ज्ञानस्य ज्ञानविज्ञानयोः सञ्चरणं कृतवन्तः। परं तादृशं तस्य ज्ञानस्य इदानीम् उपयोगिता नास्ति। दुर्भाग्यं भारतस्य यत् अस्माकं पाठ्यक्रमे नैतिकतायाः पाठस्य कृते नैतिकशिक्षा इति पुस्तकमेव नास्ति। अतः कथम् अस्माकं छात्राः नैतिकजीवनम् आदाय अस्य भारतस्य सम्पूर्णे विश्वे नेतृत्वं कर्तुं क्षमा भविष्यन्ति? अरे अस्मादृशां संस्कृतज्ञानां दायित्वं यद् वयं नैतिकतया कृते जीवामः, नैतिक आचरणे शिक्षां प्रयच्छामः, परं न जाने अस्माकं का दुर्दशा जाता। इदानीं तु लब्धास्पदोऽस्मीति विवादभीरो तितिक्षमाणस्य परिणनिन्दां यस्यागमः केवलं जीविकायै तम ज्ञानपण्यं वणिजो वदन्ति। इदानीं शिक्षकाः वणिकरूपेण कार्यं कुर्वाणा सन्ति, धनं प्राप्य जीवन्ति। परं महाकवि माघ तादृशः न आसीत्। अस्य माघस्य जयन्ती माघविषये वयम् उक्तवन्तः, श्रुतवन्तः यत् माघेन समग्रमपि धनं दान इति कृतं। तस्य पार्श्वे किमपि नासीत्। अत एव इदानीं भगवत् माघस्य नाम वर्तते क्षणे क्षणे यन्नवताम् उपैति तदेव रूपं रमणीयताया इति माघेन एव उक्तम्। अस्माकं राजस्थान भूमि गौरवान्विता वर्तते। अद्य वयं माघस्य नाम श्रुत्वा अस्माकं शिक्षकाणां मनसि तेजस्विता आगच्छति। परं केवलम् एतेनैव एकदिवसीयेन कार्येण कार्यसिद्धिः न भविष्यति। वयं प्रतिसमयं तत्र गत्वा माघस्य परिचयं प्रयच्छामः। अस्माकं भारतस्य अद्वितीय बोध आचरण प्रचारणै युक्ताः शिक्षकाः सन्ति भवन्ति विद्वांसः इदानीमपि। अतः वयं सर्वे मिलित्वा अस्य राष्ट्रस्य समुन्नतये नैतिकशिक्षायाः पाठाय नूतनान् छात्रान् नैतिकीं शिक्षां बोधयितुम् अग्रे करिष्यामः। नूनमेव अस्माकं सुधियांशः छात्राः नैतिकीं शिक्षां प्राप्य अग्रे अस्माकं राष्ट्रस्य नेतृत्वं करिष्यन्ति। अन्ते अहं जयतु संस्कृतं जयतु भारतम् इति उक्त्वा विरमामि। अब मैं आमंत्रित करूंगा प्रिया रानी जी को, जो कि राजकीय उच्च प्राथमिक संस्कृत विद्यालय खेड़ा महमूद
अलवर से पधारी हैं। परम आदरणीय आगंतुका उपस्थिता जना, अहम प्रिया रानी अध्यापिका राजकीय उच्च प्राथमिक संस्कृत विद्यालय खेड़ा महमूद अलवरम अद्य माघ उत्सवे अवसरे नैतिकताया अदनस्य आवश्यकता एवं शिक्षकस्य भूमिका उपरि स्वकीय विचारान् प्रकटयामि। अस्माकं देशः प्राचीनकालात् सामाजिक सांस्कृतिक पुरातन संस्कृतिश्च देशः अस्ति। अस्माकं प्राचीन ग्रंथेषु रामायण गीता आदिभिः नैतिकतायाः शिक्षा प्रदानः कुर्वन्ति। वर्तमान काले भारतीय जनानां मानसपटलेभ्य नैतिकता गुणानां विस्मृता जाते। वर्तमान काले नैतिक गुणानां ह्रासे निरंतर भवति। बालकस्य एके शिक्षके परम कर्तव्य भवति यत् से स्वकीय बालकानां एतेषां गुणा शिक्षा ददाति। अब मैं आमंत्रित करूंगा श्री मदनलाल शर्मा, जो कि राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय चोढ़ा जोधपुर से पधारे हैं। गुरुचरणेषु सादर प्रणीति। यथा वयम् अस्मिन् माघ महोत्सवे आयोज्यमाने अस्मिन् माघ महोत्सवे निबंध प्रतियोगिताया नाम भाषण प्रतियोगिताया विषय अस्ति नैतिकता आंदोलन की आवश्यकता और शिक्षक की भूमिका। साम्प्रतिकयुगे नैतिकता आंदोलनस्य का आवश्यकता अस्ति, तत्र शिक्षकस्य भूमिका का भवितुम् अर्हति इत्यमुं विषयम् आधारीकृत्य स्वकीयान् विचारान् प्रस्तौमि। प्रथमं तु नैतिकता का भवति। नैतिकता शब्दस्य उत्पत्ति का कथम् अस्ति। नैतिकता इत्युक्ते नीयन्ते संलभ्यन्ते उपायः आमुष्मिका अर्था अस्याम् अनया वा इत्यर्थे भावेक्तिन् इति सूत्रेण निधातो तिन् प्रत्ययेन नीति इति पदं भवति। पुनः नीति शब्देनैव ठक् प्रत्यान्तरूपं भवति नैतिकं। तत्र अपि तस्य भावस्त्वतलो इति सूत्रेण तलन्तरूपं नैतिकता इति भवति। नैतिकतायाम् अनेके गुणाः सन्ति। तत्र यथा सत्य, धर्मनिष्ठा, कर्तव्यपरायणता, अस्माकं जीवनस्य उद्देश्यानि इत्यादि सर्वैः नीतिशब्दे एव अन्तर्गतं भवति। नैतिक इति शब्दस्य कृते विश्वे ग्रीक् भाषायाम् एथोस् इति पदमस्ति, यस्य अर्थः भवति आचाराध्यायः, शास्त्रपद्धति, आचरणपद्धति इति। यद्यपि नैतिकतायाः कृते सामान्यतया वयम् उपदिशामः, छात्रान् प्रेरयामः, किन्तु छात्राः तं कार्यं स्वीकुर्वन्ति न वा एतत् प्रश्नः, एषः एव प्रश्नः अस्ति वर्तमाने। यतोहि प्राचीनकाले तु अस्माकं सन्ततिः आचारयुक्ता आसीत्, नैतिकमूल्ययुक्ता आसीत्, किन्तु सम्प्रति न दृश्यते। यतोहि कारणं किमिति इत्युक्ते एकतः विज्ञानम् अस्ति, अपरतः नैतिकमूल्यानां ह्रासः एव। यतोहि विज्ञानस्य पार्श्वद्वयं भवति, एकं भवति उन्नति, एकं भवति अवनति। यद्यपि हम भौतिकसाधनानां तु उन्नति जायते, वयं पश्यामः सर्वत्र लोकेऽस्मिन्, किन्तु नैतिकमूल्यानां ह्रासः दृश्यते। छात्रेषु तादृशाः गुणाः न सन्ति। छात्रा अत्र कारणानि बहूनि सन्ति। कारणानि कानि इत्युक्ते सर्वप्रथमं तु कारणं परिवारः एव। पूर्वं तु संयुक्तपरिवारः आसीत्, तत्र नैतिकमूल्यानाम् आधानमपि भवति स्म, किन्तु वर्तमानयुगे संयुक्तपरिवारस्थाने एकलपरिवारः अस्ति, यत्र मातापितरौ भिन्नभिन्नसंस्थासु कार्यालयेषु अन्यत्र वा कुत्रापि अर्थार्जनं कुर्वन्तः सन्ति। अर्थार्जने ते छात्रेषु नाम स्वकीयसन्तते नैतिकगुणानाम् आधानमेव न कृतवन्तः। छात्रा पृष्ठतः गृहे किं कुर्वन्ति, कुत्र गच्छन्ति, किम् आचरन्ति। अतः साम्प्रतिके युगे नैतिकता आन्दोलनस्य आवश्यकता अस्ति। छात्रेषु नैतिकमूल्यानां विकासः कथं भवेत्, यतोहि छात्रा कर्महीना सञ्जाता दृश्यते। तेषां जीवनस्य उद्देश्यं किम् अस्ति, ते किं भविष्यन्ति, किमर्थं तेषां जन्म जातः,
एतत् सर्वं विस्मृतवन्तः। यद्यपि नाम विश्वेस्मिन् विभिन्नानि आन्दोलनानि सञ्जातानि, अस्माकं भारतीयेपि विभिन्नानि आन्दोलनानि सञ्जातानि, तत्र नैतिकता आन्दोलनमपि आवश्यकमस्ति। यतोहि नाम ग्रीक, यूरोप, अमेरिका इत्यादि देशेषु नैतिकतां विहाय ते स्वकीयां संस्कृतिं नष्ट कृतवन्तः। इदानीं तेषां संस्कृतिः अपागता। भारतीयसंस्कृतिः इदानीमपि अक्षुण्णा अस्ति। तत् कारणं किं? नैतिकतारेव। यथा वयं पठामः, पाठयामः, आचार्य देवो भव, अतिथिदेवो भव, मातृदेवो भव, पितृदेवो भव, एषा संस्कृतिः इदानीं न दृश्यते। छात्राः विद्यालयं गच्छन्ति, पुनः आगत्य किं कुर्वन्ति? जङ्गम दूरवाणीं स्वीकुर्वन्ति, तत्र किमपि अनिष्टं नैतिकमूल्ये विपरीतं नाम यद् आवश्यकं नास्ति तद् पश्यन्ति। तेन तेषु व्यभिचारादयः गुणाः प्रवर्धमानाः सन्ति। तेषां गुणानाम् अपाकरणाय पुनः शिक्षायां नाम नैतिकशिक्षा सम्पादनाय एतस्य आन्दोलनस्य आवश्यकता अस्ति। यद्यपि अमेरिका, यूरोप देशयोः नैतिकतायाः ह्रासत्वेन एव अस्य आन्दोलनस्य उत्पत्तिः जाता, भारतीयेपि इदानीम् एतस्य आन्दोलनस्य आवश्यकता अस्ति। यतोहि छात्रेषु धर्मपरायणता, निष्ठा, निर्भया नाम भयरहिताः, कर्तव्यपरायणाः, एतादृशाः गुणाः, सत्यता, अहिंसा, देश, दया, धर्म इत्यादि नाम भावनायुक्ताः भवेयुः। तदर्थं नैतिकता आन्दोलनस्य आवश्यकता अस्ति। अत्र शिक्षकस्य भूमिका का भवितुम् अर्हति इति विषये किञ्चित् प्रस्तौमि। यथा अस्माकं पाठ्यक्रमः अस्ति, वयं कक्षासु किं पाठयामः? पाठ्यक्रमे एव पाठयामः। पाठ्यक्रमे के अंशाः सन्ति, तेषाम् उद्देश्यं किम् अस्ति, सर्वप्रथमम् उल्लिखितं भवति केवलं नैतिकमूल्यनां निर्धारणमेव। यद्यपि अस्माकं जीवनस्य उद्देश्यं तु भवति धर्म, अर्थ, काम, मोक्ष, पुरुषार्थ चतुष्टयस्य प्राप्ति, किन्तु इदानीं न दृश्यते एतद्। इदानीं तु केवलम् आद्यन्ते विहाय, प्रथमम् अन्तिमं च विहाय, केवलं मध्ये द्वयमस्ति, अर्थं कामं च, तदेव अर्जयन्ति जनाः। कथमपि भवेत्, येन केनापि प्रकारेण भवेत्, केवलम् अर्थम् अर्जयामः, कामं च। अतः नैतिकता आन्दोलनस्य आवश्यकता अपि अस्ति। एष आन्दोलनः कः आभवेत्, कस्य भूमिका नाम कः येषां भूमिकां निर्वहेत्, तत्र वदामि शिक्षकः एव प्रथमं भवितुम् अर्हति। यतोहि इदानीं एकलपरिवारः अस्ति, तत्र मातापितरौ न भवन्ति, छात्राः परिवारे बहु कालम् एकाकी एव भवन्ति। अब मैं आमंत्रित करूंगा श्री रविकांत शर्मा जी को, जो कि राजकीय प्रवेशिका संस्कृत विद्यालय बालोतरा बाड़मेर से पधारे हैं। उच्चैरस्यति मंदताम रसताम जाग्रत कलंकैरवै ध्वंसम हस्तयते च या सुमनसाम उल्लासिनी मानसे दुष्टोद्यन्मदनाशनार्चिरमला लोकत्रयी दर्शिका सा नेत्रैतैव खण्डपरशोर्वाग्देवता दिव्यतु आपरितोषाद् विदुषां न साधुमन्ये प्रयोग विज्ञानं बलवदपि शिक्षितानाम् आत्मनीय प्रत्यं चेतः। अभिवादे, अहमस्मि रविकांत शर्मा, राजकीय प्रवेशिका संस्कृत विद्यालय बालोतरा शहर बाड़मेरमित्यतः। अत्र भवतां भवतीनां च स्वागतम् एतस्यां विद्वत्सभायां। विषयोऽस्ति वर्तमान समये नैतिकता आन्दोलनस्य आवश्यकता, शिक्षकाणां तत्र भूमिका। मानवः एकः सामाजिक प्राणी अस्ति। समाजे वासार्थं केषाञ्चित् सामाजिक मानदण्डानां पालनम् अनिवार्यमस्ति। सामाजिक मानदण्डेषु सत्यं, नैतिकता, अहिंसा, परोपकारः, नम्रता इत्यादीनां गुणानां सन्निवेशोऽस्ति। कस्यापि व्यक्तेः व्यक्तिगत सफलतायै, व्यावसायिक सफलतायै च नैतिकताख्यगुणस्य बहु आवश्यकता अस्ति। अस्माकं कृते किम् उचितं, किम् अनुचितं, किं शास्त्रयुक्तं, किं शास्त्रविरुद्धम् इति ज्ञानमेव नैतिकता कथितुं शक्यते। पंडित विष्णु शर्मणा विरचितं पंचतंत्रस्य लब्धप्रणास अंतर्गतं कथितं अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि उपस्थिते न च कृत्यं परित्याज्यम् एष धर्मः सनातनः भर्तृहरणापि निन्दन्तु नीति निपुणा यदि वास्तुवन्तु लक्ष्मी समाविशतु गच्छतु वा यथेष्टम् अद्यैव वा मरणमस्तु युगान्तरे वा न्यायात् पथः प्रविचलन्ति पदं न धीराः। वर्तमान समय नैतिक मूल्यानां पतनं दृश्यते। पाश्चात्य संस्कृति प्रभावेण अस्माकं देशस्य नैतिक मूल्येषु अधोगति दृश्यमाना अस्ति। भौतिकतावाद कारणात्, अर्थस्य बहुलिप्सा कारणात्, नैतिकता विरहत्वात् समाजे सर्वत्र भ्रष्टाचारः, अशिष्टाचरणः, शास्त्रविरुद्ध कर्माणि प्रचलितानि सन्ति। अर्थ पिपासा एव कारणमस्ति। ईशावास्योपनिषदि
हिरण्यमयेन पात्रेण सत्यस्यापि तं मुखं तत्तं पूषणपावृणु सत्यधर्माय दृष्टये सत्यं नैतिकता हिरण्यमयं पात्रं हिरण्यमयेन पात्रेण सत्यस्य मुखमापिहितं महाकवि कालिदासेन मालविकाग्निमित्रे कथितं लब्धास्पदोऽस्मीति विवाद वीरो तितिक्षमाणस्य परेण निन्दा यस्याग्नः केवल जीविकायै तं ज्ञानपण्यं वणिजं वदन्ति परञ्च अर्थ पिपासा एतादृशी अस्ति किं भर्तृहृणा उक्तं जातिर्यातुरसातनं गुणगणै तत्राप्यतो गच्छतां शीलं शैलतटात् पततु अपि जनो सन्दय्यतां वह्निना शौर्यं वैरिणि वज्रमासु निपततु अर्थोऽस्तु न केवलं येनैकैन विना गुणा तृणलवा प्रायासमस्ताय मे सर्वे गुणा काञ्चनमाश्रन्ति इति अनया भावनया अर्थभावना प्राबल्यात् नैतिक मूल्यानां पतनं दृश्यते शिक्षकः एव नैतिक शिक्षा दातुं समर्थो अस्ति शिक्षकः न केवलं व्यक्तिविशेषस्य अपि तु राष्ट्रस्य युगनिर्माता अस्ति उदाहरणमपि द्रष्टुं शक्यन्ते एकः प्रस्त्रः अस्ति सः प्रस्त्रः कुरूपः उन्नतावनतः जीर्णशीर्णः क्षतविक्षतः अस्ति कर्मकराः मूर्तिकाराः वा वारं वारं प्रहारं कृत्वा तं प्रस्त्रं मूर्तिं करोति एवमेव प्रकारेण ब्रह्मचर्य आश्रमे अथवा प्रथम कक्षायां ये छात्राः अध्ययनार्थं प्रविशन्ति चेत् सद् असद् विवेकिनी बुद्धिहीना सन् बालकाः प्रस्त्रवन्तः एव सन्ति अध्यापकः नैतिक शिक्षा ज्ञान प्रदानेन तान् परिमार्जयति तैत्तरीय उपनिषदे कथितं पूर्वं प्रमाणमस्ति प्राचीनकाले शिष्याः गुरूणां समीपे यदा अध्ययनार्थं गच्छन् तदा विद्या अध्ययनानन्तरं समावर्तन दीक्षांत समारोह समय गुरुः उपदिशन्ति तान् किं सत्यं वद धर्मं चर स्वाध्यायात् मा प्रमदे सत्यात् न प्रमदितव्यं धर्मात् न प्रमदितव्यं स्वाध्यायात् न प्रमदितव्यं मातृदेवो भव पितृदेवो भव अतिथिदेवो भव आचार्यदेवो भव यानि अस्माकं सुचरितानि तानि त्वया उपास्यानि नो इतराणि यानि अनवद्यानि कर्माणि तानि त्वया उपास्यानि नो इतराणि एवं च किं चाणक्यस्य उदाहरणं येन घनानन्दस्य पाप युक्तस्य शासनस्य अन्तं कृत्वा चन्द्रगुप्त राजा स्वीकृतवान् कथितं सभायां मध्ये नैतिक आन्दोलन विषये मोचयामि चैमां शिखां ज्वलन्तीं ब्रह्म तेजसा सैवंशे तै सन्नष्टे ग्रन्थिष्यामि पुनश्च ताम् इति डॉक्टर APJ अब्दुल कलाम महोदयाः लाल बहादुर शास्त्री महोदयाः सर्वपल्ली राधाकृष्ण महोदयाः दयानंद सरस्वती महोदयाः रामकृष्ण परमहंस महोदयाः शिक्षकाणाम् उदाहरणमस्ति अतः वर्तमान समयेपि नैतिक आन्दोलने शिक्षकाणां महती आवश्यकता अस्ति अस्माकं देशे शिक्षकाणां परम्परा अति प्राचीना अस्ति शिक्षकः गुरुवः उपदिशन्ति ते समाजस्य निर्माणं कुर्वन्ति ते ज्ञानोपदेशवारिणा निर्मलं बुद्धिं ज्ञानोपदेशवारिणा सर्वेषां बुद्धिं प्रक्षालयन्ति अन्तःकरणानि च निर्मलानि कुर्वन्ति प्रायः अभिभावकसमीपे तु समयः नास्ति आर्थिकयुगे भौतिकवादे अतः 10 वादनात् चतुर्वादनपर्यन्तं सप्तवादनात् 1 वादनपर्यन्तं छात्राः अध्यापकसमीपे कालं यापयन्ति किल अतः एवं च भर्तृणा दाक्षिण्यं स्वजने दया परिजने साठ्यं सदा दुर्जने शौर्यं प्रीति साधुजने नयो निपजने विद्वज्जने चार्जवम् इति कथितं कदा इदानीं मया विरम्यते कालो जातो धन्यवादः। अब मैं आमंत्रित करूंगा श्री अग्निमित्र शास्त्री जी जो कोटा संभाग में राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय चेचट कोटा से बता रहे हैं। अग्निमित्र जी। सर्वेभ्यो नमः। ओम विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। ओम शांति शांति शांति। ओम अत्र सभागारे समुपस्थिता निर्णायका महानुभावा विद्वद्वद् अग्रगण्याः मया सह संभागिनः अहम अग्निमित्र शास्त्री भवतां सर्वेषाम् अभिनन्दनं करोमि। मान्या अस्मिन् महाग महोत्सवे अद्य अस्माकं विषयः वर्तते नैतिकता आंदोलन, आज की आवश्यकता और शिक्षक की भूमिका। अयि मान्या महानुभावा, सर्वप्रथमम् अस्माकं समक्षे प्रश्नोऽयं समुत्पद्यते यत् किं नाम नैतिकता आंदोलनमिति। वस्तुतः महानुभावा, अस्माकं देशे नैतिकता आंदोलनम् इति संप्रत्यय कॉन्सेप्ट इति आंग्लभाषायां पाश्चात्य देशात् समागतोऽस्ति। विगत शताब्द्याम् अमेरिका मध्ये यूरोप मध्ये बहूनि आंदोलनानि जातानि। प्रारंभकाले नैतिकता आंदोलनस्य स्थितिः धार्मिकी सांस्कृतिकी आसीत्, किन्तु यदा परिवर्तनं सञ्जातः तदा अस्माभिः दृष्टम् अमेरिकादेशे वर्णभेद निरोधाय रंगभेद इति नीति अपाकरणाय
यद आंदोलनम प्रवर्तितम तस्य प्रारंभादेव नैतिकता आंदोलनम इति शब्द अस्माकं समक्षे आधुनिक युगे समागतोऽस्ति। भारत देशेपि यदि वयं पश्यामः तद अस्माकं विगत शताब्द्यां स्वामी दयानंद सरस्वतीना, राजा राम मोहन राय महोदयेन, ज्योतिबा फूले, महात्मा ज्योतिबा फूलेन इत्यादि भी, स्वामी विवेकानंद सरस्वतीना इत्यादि भी शिक्षकैः अस्माकं समाजे जनजागरणाय, कुप्रथानां निरोधनाय, अपावारणाय नैतिकता आंदोलनं प्रचालितम्। अयि मान्या महानुभावा, यदि वयं विस्तरेण पश्यामः तर्हि वयं दृष्टामः आधुनिक काले अपि नैतिकता आंदोलनं नाधिकं स्मरामः वयम्। अन्ना हजारे महाभागः समाजे व्याप्तानां भ्रष्टाचारणस्य निवारणाय यद जन आंदोलनं प्रवर्तितं तद नैतिकता आंदोलनम् इति अस्ति। अतः इदं कथितुं शक्यते यत् नैतिकता आंदोलनस्य समाजे महती भूमिका वर्तते, महती आवश्यकता वर्तते। वस्तुतः समाजे उत्पन्नानां समस्यानां समाधानाय, जनजागरणाय, सर्वकारम् उद्बोधयितुं यद आंदोलनं जनैः क्रियते तद आंदोलनम् एव नैतिकता आंदोलनं भवति। किन्तु एतस्य आंदोलनस्य सफलता निर्भरं करोति नैतिक गुणान् प्रति। यदि मानवे नैतिक गुणा न वर्तते तदा नैतिकता आंदोलनं कदापि सफलतां न प्राप्नोति। आधुनिक काले वयं पश्यामः परिवारे, समाजे, कार्यालये, प्रान्ते, राष्ट्रे यत्र कुत्र सर्वत्रापि नैतिक मूल्यानां ह्रासो दृश्यते, तत्र मानवोचित गुणानाम् अभावः वर्तते। एतादृश स्थितितु नैतिक आंदोलनस्य सफलता कथं भविष्यति इति विशेष भूमिका शिक्षकस्य उपरि निर्भरं कर्तुं शक्यते, निर्भरः भवति विशेष भूमिका। यतो यदि वयं पश्यामः जनैः कस्य पक्षः ग्रहणीयः, कस्य पक्षः न ग्रहणीयः, कः शिक्षितुं समर्थः अस्ति, शिक्षकः एव एतद् ज्ञानं दातुं समर्थः अस्ति यद् अस्य विषयस्य वयं समर्थनं कुर्मः, अस्य च वयम् असमर्थनं कुर्मः। अतः शिक्षकस्य भूमिका नैतिकता आंदोलनस्य प्रति महती वर्तते। वयं नाधिकं दूरं गच्छामः, अस्माकं राजधान्यां देहल्यां निर्भया इति दुष्कर्म कांड, विवित्स्य कांड संजातः। तत्र जनैः आंदोलनं कृतं, तस्य एव परिणामः अभवत् यद् ये अपराधिनः आसन् तेषां कृते मृत्युदण्डः अभवन्। अतः नैतिकता आंदोलनं परम आवश्यकं समाजे, किन्तु तस्य सफलता शिक्षकस्य उपरि एव निर्भरं भवति। अस्माकं शास्त्रे उक्तं वर्तते, मातृमान् पितृमान् आचार्यवान् पुरुषो वेद शतपथ ब्राह्मणे एतद् वाक्यं वर्तते। अत्रापि आचार्य इति पदेन शिक्षकस्य समाजे महती भूमिका स्वीकृता। तथा च महाभारते अपि उक्तं, तत्र शरीरमेव सृजते माता पिता च भारत, आचार्य शिष्टा जाति सा दिव्या सा च अजरामरा। यद् आचार्य सृजनं करोति, शिक्षकः सृजनं करोति, तेन एव समाजस्य निर्माणं भवति। नैतिकता आंदोलनस्य सफलता शिक्षकोपरि वर्तते। चाणक्यस्य उदाहरणम् अस्माकं समक्षे अस्ति। तेन जन आंदोलनं चालितम् अस्माकं भारतदेशात् यवनः बहिष्कृतः। इदमेव वक्तुम् अहं स्वकीयं वाणीं विवरामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अब मैं आमंत्रित करूंगा श्री सोहनलाल जी मीणा को, जो कि राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय चेचट कोटा से पधारे हैं। सोहनलाल जी। सर्वेभ्यो नमो नमः। नैनम नीति इति नीति, नैतिकस्य भाव नैतिकता। यया कार्यकरणेन मानवस्य जीवनं सुचारु सफलं च भवति, सा नीति कथ्यते। नित्यः चलनेन व्यवहारेण च समस्तलोकस्य कल्याणं भवति। नैतिकता अस्माकं मानवजीवनस्य महत्वपूर्णम् अङ्गम् अस्ति। नैतिकतायां विना मानवस्य जीवनं निरर्थकम् एव अस्ति। अतः प्राचीनकालतः मानवस्य मूल्यबोधः एकम् एव अस्ति, नैतिकता। पुराणकालादेव एव अस्माकं भारतीयकवयः, अस्माकं भारतीयाः अनेकानि श्लोकं नीतिवाक्यानि रचयन्, यथा विदुरनीति, चाणक्यनीतिः, हितोपदेश, पंचतंत्रम,
इत्यादीनः। यदि नैतिक आन्दोलनस्य अद्य आसक्तया विषये वयं जानीमश्चेत् नैतिक आन्दोलनस्य शब्दस्य प्रयोगं सर्वप्रथमं संयुक्तराज्ये अमेरिका देशस्य फेलिक्स् एड्लर् महोदयेन कृतं। फेलिक्स् एड्लर् महोदयेन नैतिक आन्दोलनस्य उद्देश्यम् एकमेव अस्ति, स अस्ति प्रत्येक मानवे एक उत्तम चरित्रस्य उत्पादनम्। नैतिक आन्दोलन विषये अहं चिन्तयामि चेत् नैतिक अद्य सर्वत्र समाजे नैतिकतायाः चारित्रिक ह्रासः सर्वत्र दृश्यते। समाजे दुराचारः, भ्रष्टाचारः, पाश्चात्यसंस्कृत्याः अनुकरणं, समयस्य दुरुपयोगः, अकर्मण्यता, अकर्तव्यनिष्ठाः, नैतिक आचरणस्य अभावः सर्वत्र दृश्यते। अतः कथं शक्यते यत् ये नैतिक कथं शक्यते यत् नैतिकता परम आवश्यकी वर्तते। नैतिकता आचरणेन व्यक्ते समाजस्य च जीवनं विकासोमय जायते। नैतिक आन्दोलनं नैतिक व्यक्तेः जीवनं त्यागः, तपः, विनयशीलता, सत्यप्रियता इत्यादीनि नैतिकगुणान् उत्पद्यन्ते। यदि समाजः को अपि दुष्करं कार्यं भवति चेत् तस्य ज्ञानस्य कृतेः समाजे नैतिक आन्दोलनं भवितुं शक्यते। यथा 2012तमे वर्षे निर्भया काण्डे देहल्यां समस्त भारतदेशः कैण्डल मार्च नैतिकतायाम् आन्दोलनम् अभवत्। यथा 2021तमे वर्षे कृषक आन्दोलनम् अपि अभवत्। स एव नैतिक आन्दोलनम् अपि कथितुं शक्यते। अतः मानवजीवनस्य नैतिकता परम आवश्यकी। नैतिकताया अस्माकं सामाजिकसम्बन्धाः, अस्माकं अन्तर्राष्ट्रीयसम्बन्धाः अपि दृढा भवन्ति। नैतिकतायाः उत्तम चारित्रिक संरक्षकाः तथा च नैतिकता मानवजीवनस्य आधारो अस्ति। नैतिकता विषये नैतिक आन्दोलनस्य विषये शिक्षकस्य महती भूमिका अस्ति। शिक्षकः छात्रस्य अन्ते ये मानवीयगुणाः सन्ति, यथा सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः, भूतैः न प्रमदितव्यः, एतैः दया, सहिष्णुता, परोपकारः, क्षमा इत्यादीनि यदि छात्राणाम् अन्ते शिक्षकः एव कर्तुं शक्यते। अतः अस्माकं समाजे अत्र द्रष्टुं शक्यते यत् सर्वत्र दिक्षु नकल प्रचारः सर्वत्र दरीदृश्यते। बालकाः पठनम् अभिरुचिं विशेष अभिरुचिं न प्रदर्शयन्ति, केवलं दिक्षु नकल इत्यस्य भ्रमन्तः नकलगिरोः भ्रमन्तः एव दरीदृश्यते। अधुना द्रष्टुं शक्यते रीट् परीक्षायाम्। अतः अद्यतनः युवकाः भाविनि काले देशस्य कर्णधारा भविष्यन्ति। यस्य देशस्य युवकानाम् एतादृशी शोचनीय दशा वर्तते, तर्हि किं भविष्यति तस्य देशस्य। अतः शिक्षकस्य परम कर्तव्यम् अस्ति यत् यही समाजे नैतिक आचाराः, उत्तम निर्णयशक्तिः, स्व बालकां प्रति आशावादी दृष्टिकोणः इति विद्यार्थिनाम् अन्ते जागरणं कुर्यात् शिक्षकः एव। अब आमंत्रित हैं श्री चंद्रकांत शर्मा, राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय समीनाखेड़ा उदयपुर संभाग से। सर्वेभ्यो नमो नमः। अद्य अस्माकं विषयः वर्तते नैतिक आन्दोलने नैतिकशिक्षायाः आवश्यकता, शिक्षकस्य च भूमिका। कस्यापि राष्ट्रस्य, समाजस्य वा विकासाय नैतिकशिक्षायाः आवश्यकता भवत्येव। शिक्षा एव समाजस्य मेरुदण्डः भवति। यस्य मेरुदण्डः सम्यक् न भवति तस्य शरीरं मनश्चापि विकृतं भवत्येव। सम्प्रति डिजिटल युगस्य प्रारम्भः अभवत्।
डिजियुगेन अनेन लाभोऽपि भवति हानिरपि। डिजियुगेन अनेन मानवस्य आहारे व्यवहारे परिवर्तनम् आयाति। समाजं प्रति मानवस्यापि उत्तरदायित्वं भवति, तत्र पूर्णनिष्ठा अपेक्षिता। परन्तु सम्प्रति समाजे सर्वत्र पापाचारः, भ्रष्टाचारः, नैतिकमूल्यस्य ह्रासः दृश्यते। एवमेव आधुनिक समाजे छात्रेषु अपि नैतिकमूल्यानां, भावानां, विचाराणां न्यूनता दरीदृश्यते। अद्यतनीया या शिक्षा वर्तते सा व्यवसायोन्मुखी दरीदृश्यते। अस्माकं शास्त्रे यल्लिखितं यद् विद्या ददाति विनयं विनयात् याति पात्रतां पात्रत्वात् धनमाप्नोति धनात् धर्मः ततः सुखम् इत्यत्र सर्वे जना प्रथम पंक्ते अध्यारं विना धनात् धर्मः ततः सुखम् इत्यस्य अध्यारे लग्ना मग्ना निमग्ना सन्ति। येन केन प्रकारेण धनस्य प्राप्तिर्भवेत् इत्येव ते चिन्तयन्ति। परन्तु अस्माकं भारतीय परंपरायां नैतिक शिक्षाया महती आवश्यकता वर्तते। नैतिक मूल्यं विना मानवस्य जीवने अमानुष प्रवृत्ति क्रूरश्च मानवः भवति। तैत्तिरीयोपनिषदि अपि वर्णितं वर्तते यद् सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमद मातृदेवो भव पितृदेवो भव आचार्यदेवो भव इति। मनुनापि उक्तं यत् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्यायशो बलम्। अर्थात यह मानव अभिवादन युक्तः शील युक्तः भवति तस्य चत्वारि आयु विद्या यशो बलम् इति वर्धन्ते। अनेन ज्ञायते यत् अस्माकं संस्कृति नैतिक शिक्षया परिपूर्णा। एवमेव विद्यालये शिक्षकस्यापि महती भूमिका वर्तते। शिक्षक एव छात्रस्य कृते मेरुदण्ड इव भवति। यदि शिक्षक स्वजीवने नैतिक दायित्वान् सम्यक्तया पालयति तदा स उत्तम छात्रस्य निर्माणं कर्तुं शक्यते। अतः शिक्षकस्य अत्र भूमिका महत्वपूर्णा वर्तते। परन्तु सम्प्रति आधुनिक शिक्षायां सर्वे छात्रा अध्ययनं तु कुर्वन्ति परं तत्र मननं निदिध्यासनं न दृश्यते। मननम् इत्यस्य अभिप्रायः चिन्तनमिति। छात्रा विद्यानां नरस्य रूपमधिकं प्रच्छन्नगुप्तं धनम् इत्यादीनां श्लोकानां पाठं तु कुर्वन्ति परं तत्र मननं निदिध्यासनं न दृश्यते। मननम् इत्यस्य अभिप्रायं चिन्तनमिति ते न चिन्तयन्ति। एतादृशानाम् आदर्शानां ग्रहणेन स्वजीवने कीदृशं परिवर्तनम् आयाति इति ते न चिन्तयन्ति। निदिध्यासनं तु बहु दूरं वर्तते। प्राचीन गुरुकुल परंपरायां छात्रा गुरुपदेशान् विषये तथैव अंगीकृत्य गुरुपदेशान् तथैव आचरति स्म। शुकनासोपदेशे शुकनासः चन्द्रापीडं गुरुपदेशानां विषये वदति यद् भवादृशा एव भवन्ति भाजनानि उपदेशानाम्। अवगतमलेः मनसि स्फटिकमणाविव रजनीकरगभस्तयो विशन्ति उपदेशगुणाः। गुरुवचनममलमपि सलिलमेव महद् उपजनयति। श्रवणस्थितं शूलमभ्यस्य इतरस्य तु अंधकारमेव सकलम् अमलं दूरीकरोति। अर्थात शुकनासोपदेशे शुकनासः चन्द्रापीडं वदति यद् गुरुपदेशेन छात्रेषु परिवर्तनं समायाति। अतः आधुनिक समयेपि छात्रे अंधकारगत दोष दूरीकरणार्थं गुरुनिशाकर इव। अतः इत्येव वदामि यत् छात्रः कीदृशोऽपि स्यात् भूपति वा नरो वा तत्र उत्तम नैतिक शिक्षाया आवश्यकता तु भवत्येव। इत्येव जयतु संस्कृतं जयतु भारतम्। अब आमंत्रित है समीक्षा जैन जी जो कि राजकीय उच्च प्राथमिक संस्कृत विद्यालय नागदा छोटी उदयपुर संभाग से पधारी हैं। समीक्षा जैन। सर्वेभ्यः नमो नमः। माघ महोत्सव स्यो प्लस्ये समायोजितायाम् अस्यां प्रतियोगितायाम् अहं समीक्षा जैन अभिनंदनं करोमि। अद्यतनीय प्रदत्ते विषये
नैतिकताया आन्दोलनं वर्तमानस्य आवश्यकता तथा तस्मिन् शिक्षकस्य भूमिका इत्यस्मिन् मम विचाराः एवं प्रकारेण सन्ति। भारतदेशः प्राचीन संस्कृत्याः उपासका वर्तते। भारतभूमि देवानां पुण्यभूमि इति नाम्ना अभिधीयते। यतोहि नैतिक सामाजिकं च मूल्यानाम् इतिहासः वयम् उत्तराधिकाररूपेण प्राप्तवन्तः। सम्प्रति सम्पूर्ण विश्वे भारतदेशः नैतिकतायाः पर्यायः मन्यते, किन्तु पाश्चात्यसंस्कृत्याः अन्धानुकरणेन अस्माकं नववंशजेषु पतितायां नैतिकतायाः पतितं महत् चिन्तायाः विषयो अस्ति। सत्पुरुषाणाम् आचरणं सदाचारः कथ्यते, यथा अन्येषां प्रति सद्व्यवहारः, अतिथिसत्कारः, निर्दोष निस्वार्थपूर्ण भावनया कर्ता शिष्टाचारः बहुमानं शिष्टाचारः कथ्यते। छात्राणां हृदये शिष्टाचारस्य बीजवपनं बाल्यकालात् एव कर्तव्यं भवति। अर्थात् विद्यार्थीरूपेण बालकः विद्यार्थीरूपेण शनैः शनैः विकासं प्रति अग्रसरः भवति। उक्तं च विद्यायुक्तेन एकेनापि सुपुत्रेण विद्यायुक्तेन साधुना, एकेनापि सुपुत्रेण विद्यायुक्तेन साधुना आहादितं कुलं सर्वं यथा चन्द्रेण सर्वरि। अस्माकम् ऐतिहासिक नायकेषु वीर शिरोमणि महाराणा प्रतापः, छत्रपति शिवाजी महाराजः एवमेव अस्माकं धर्मग्रन्थेषु यथा रामायणं, महाभारतं, श्रीमद्भगवद्गीता इत्यादिषु पुनश्च अस्माकं पारिवारिक परिदृश्ये अपि वयं शिष्टता, नैतिकता, सद्विचार, करुणा, प्रेम, त्याग भावना, सहानुभूति, कर्म कर्तव्यानां च शिक्षा अवगन्तुं शक्नुमः। समाजे शिक्षकस्य भूमिका निर्मातारूपेण अतीव महत्वदायिनी वर्तते। परिपक्व नैतिक व्यक्तित्वानां सृजनं शिक्षकानाम् उत्तरदायित्वम् अस्ति। यतोहि गुरुं विना ज्ञानस्य अवधारणा एव व्यर्थः। लघुवयानां बालकानां मनसि शिष्टाचार ज्ञानं सभ्यता संस्कृतिं प्रति गर्वानुभूते भावनाया विकासः शिक्षकेन एव सम्भवति। राष्ट्रपिता महात्मा गांधी महोदयेन स्वकीय आत्मकथायां शिक्षकानां विषये विस्तृतरूपेण उल्लिखितं। ते कथयति यत् शिक्षायाः मूल उद्देश्यं चरित्रनिर्माणं भवेत्। शिक्षकः छात्राणां चारित्रिक विकासोपरि ध्यायित्वं भवति। सम्प्रति नैतिक मूल्यानाम् अभावे समाजे पारिवारिक विच्छेदः सर्वत्र परिदृश्यते। अस्मात् विपरीतं प्राचीन समये संयुक्त परिवारेषु अपि जनाः परस्परं स्नेह संयोगेन सुखेन वसित स्म। कारणं यत् ते नैतिक मूल्ययुक्ताः आसन्। उक्तं च अस्माकं शास्त्रेषु अपि उक्तं यत् राष्ट्रं समाजतः सिद्ध्येत् समाजो व्यक्तिभिस्थितः व्यक्तिश्चरित्रतः सिद्ध्येत् चरित्रं तोच शिक्षया। अतः सुतरां सिद्धं चद सम्प्रति नैतिक आन्दोलनस्य महती आवश्यकता वर्तते। अस्मिन् शिक्षकाणां नेतृत्वम् अपरिहार्यम् अस्ति। सदाचरणं नैतिकता न केवलं वचनेषु अपितु कृत्वा बोधनीयं ज्ञापनीयम्। अस्तु, धन्यवादः। जयतु भारतम, जयतु संस्कृतम। हमारा प्रथम सत्र जो शिक्षक भाषण प्रतियोगिता थी वो समाप्त हो चुकी है। जो शिक्षक वर्ग में प्रतियोगिता बहुत कठिन थी और इसमें से जो 3 चुनना बड़ा मुश्किल था।
लेकिन बड़ी निर्णायक मंडल को बहुत ज़्यादा परेशानी के बाद में 3 लोगों का चयन, ये मानो कि बहुत समय लग गया चयन करने में। 33 स्थान पर जो जिनका नाम मैं लेना चाहूँगा, वैसे तो देखो सारे ही पहले स्थान पे हैं, कोई भी कम नहीं था, पर फिर भी तीसरे स्थान पे मैं बोल रहा हूँ। वजह तीसरे स्थान पे बोलते हुए मुझे बड़ा मेरी जीभ भी लड़खड़ा रही है कि कैसे बोलूँ मैं, वो तीसरे स्थान पे कैसे हो सकते, पर हैं देखो जो है को 3 तो चुनने थे ही। तो तीसरे स्थान पे जो है वो है दुर्गा प्रसाद शर्मा, डॉक्टर दुर्गा प्रसाद जी। इनको पुरस्कार राशि के रूप में 1100 रुपये का चेक और प्रमाण पत्र दिया जा रहा है। डॉक्टर दुर्गा प्रसाद शर्मा जो कि संभागीय कार्यालय जयपुर में पदस्थापित हैं। अब नंबर आता है दूसरे स्थान का। देखो बहुत चयन बहुत कठिन था और एक एक नाम बड़ा कठिन हो रहा है। दूसरे स्थान पर नरेंद्र महर्षि, नरेंद्र महर्षि राजकीय वरिष्ठ उपाध्याय संस्कृत विद्यालय हमीरगढ़ भीलवाड़ा। इन्हें 3100 रुपये यानी 3100 रुपये का चेक और प्रमाण पत्र दिया जा रहा है। नरेंद्र महर्षि को बहुत बहुत बधाइयाँ और तालियां जोरदार बजनी चाहिए, क्योंकि अब जो सबसे कठिन नाम था पहले स्थान के लिए, और ये बहुत ही कठिन था, लेकिन देखो चुनाव में पहले स्थान पर जिनका नंबर आया है वो है श्री रविकांत शर्मा। रविकांत जी के लिए जोरदार तालियां। राजकीय प्रवेशिका संस्कृत विद्यालय बालोतरा शहर में ये पदस्थापित हैं। इन्हें 5100 रुपये का चेक और प्रमाण पत्र दिया जा रहा है। रविकांत शर्मा को बहुत बहुत बधाइयाँ।